ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ भृगुर्वै वारुणिः वरुणं पितरमुपससार अदिहि भगवो ब्रह्मेदि तस्मायेतत्प्रोवाच अन्नं प्राणं चक्षुश्रोत्रमनोवाचमिति तगुंहोवाच यथो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभीशं विशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेदि सदभूतप्यद सदभस्तप्त्वा अन्नं ब्रह्मेदि व्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयत्यभीशं विशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदिहि भगवो ब्रह्मेदि तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेदि सदभूतप्यद सदभस्तप्त्वा प्राणो ब्रह्मेदि व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयत्यभीशं विशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदिहि भगवो ब्रह्मेदि तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेदि सदभूतप्यद सदभस्तप्त्वा मनो ब्रह्मेदि व्यजानात् मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनः प्रयत्यभीशं विशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदिहि भगवो ब्रह्मेदि तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेदि सदभूतप्यद सदभस्तप्त्वा विज्ञानं ब्रह्मेदि व्यजानात् विज्ञानाद्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानं प्रयत्यभीशं विशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदिहि भगवो ब्रह्मेदि तगुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेदि सदभूतप्यद सदभस्तप्त्वा आनन्दो ब्रह्मेदि व्यजानात् आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयत्यभीशं विशन्तीति सैषा भार्गवी वारुणी विद्या परमे व्योमन् प्रतिष्ठिता य एवं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं न निन्द्यात् तद्व्रतं प्राणो वा अन्नं शरीरम् अन्नादं प्राणे शरीरं प्रतिष्ठितं शरीरे प्राणप्रतिष्ठितः तदेतदन्नमन्ये प्रतिष्ठितं स एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं न परिसक्षीत तद्व्रतम् आपो वा अन्नं ज्योतिरन्नादम्
अप्सु ज्योतिप्रतिष्ठितं ज्योतिषापप्रतिष्ठिताः तदेदधन्न मन्ये प्रतिष्ठितं स येदधन्न मन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं बहुकुर्वीत तद्व्रतं पृथिवी वा अन्नम् आकाशो अन्नादः पृथिव्याम् आकाशः प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेदधन्न मन्ये प्रतिष्ठितं स येदधन्न मन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या न कञ्चन वसतौ प्रत्यासक्षीत तद्व्रतं तस्माद्धया कह्या च विदया बहुवन्नं प्राप्नुयात् अराध्यस्मा अन्नमित्यासक्षते एतद्वै मुखतोः अन्नगं राद्धं मुखतोऽस्मा अन्नगं राध्यते एतद्वै मध्यतोः अन्नगं राद्धं मध्यतोऽस्मा अन्नगं राध्यते एतद्वा अन्ततो अन्नगं राद्धं अन्ततोऽस्मा अन्नगं राध्यते य एवं वेद क्षेम इति वाचि योगक्षेम इति प्राणापानयोः कर्मेदि हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायौ इति मानुषी समज्ञाः अत दैवीः तृप्तिरिति वृष्टौ फलमिति विद्यति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीत प्रतिष्ठावान् भवति तन्मह इत्युपासीत महान् भवति तन्मन इत्युपासीत मानवान् भवति तन्नम इत्युपासीत नम्यन्ते स्मै कामाः तद्ब्रह्मेत्युपासीत ब्रह्मवान् भवति तद्ब्रह्मण परिमर इत्युपासीत पर्येण म्रियन्ते दुषन्तः सपत्नाः पर्येः प्रियाः भातृभ्यः यच्छायं पुरुषे यच्छासावादित्ये स एकः स एवं वित् अस्माकं लोकात् प्रेत्य एतमन्नमयमात्मानमुपसंक्रम्य एतं प्राणमयमात्मानमुपसंक्रम्य एतं मनोमयम् आत्मानमुपसंक्रम्य एतं विज्ञानमयम् आत्मानमुपसंक्रम्य एतम् आनन्दमयम् आत्मानमुपसंक्रम्य इमान् लोकान् कामानि कामरूप्यन् सञ्चरन् एतः सामगायन्नास्ते हावु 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 अहमन्नमहमन्नमहमन्नम् अहमन्नादो अहमन्नादो अहमन्नादः अगहुं श्लोककृदहगुं श्लोककृदहगुं श्लोककृद् अहमस्मि प्रथमजा हृदास्य पूर्वं देवेभ्यो अमृतस्य नाभायि यो मा दधाति स इदेव मा आवाह अहमन्नमन्नमदन्तमाद्मि अहं विश्वं भुवनमभ्यभवाम् सुवर्णज्योतिः य एवं वेद इत्युपनिषत् ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः हरिः ॐ।